अभिवादे अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। वन्दे मातरम् इत्येतस्य राष्ट्रगीतस्य 50-अधिकैकशतवर्षपूर्तिक्रमम् आधृत्य लोकसभायां स्यात् अद्य ऐतिहासिकी चर्चा। प्रधानमन्त्री नरेन्द्र मोदी अद्य मध्याह्ने 12:00 चर्चायाः एतस्याः कुर्यात् समारम्भम्। निरन्तरं 10 होराः यावत् प्रचलेत् अद्य विशेषसत्रम्। DGCA इत्येतस्य कारणख्यापनसन्देशस्य प्रत्युत्तरार्थमद्य सायं 6:00 यावत् समयः अस्ति विनिर्धारितः। प्रशासनस्य अधिकसाकाङ्क्षकार्यान्वयनदृष्टेः परं विमानसेवासञ्चालने परिष्करणं सततमस्ति दृश्यमानम्। पूर्वरेलमन्त्रिणं लालू प्रसादं समेत्य तदीयपरिवारजनान् आलक्ष्य अद्य स्यात् निर्णयः। भूमिप्रदानापेक्षया वृत्तिसमर्पणपरे प्रकरणे दिल्ल्याः राउज़ एवेन्यू कोर्ट इत्यत्र स्यात् वादश्रवणम्। अथ ISSF वर्ल्ड कप इत्याख्यप्रतियोगितायां भारतस्य सम्यक् प्रदर्शनम्। सिमरनप्रीत इत्येतया स्वर्णपदकं विजितम्। ऐश्वर्य तोमर अनीश भानवाला इत्येताभ्यां च जितं रजतपदकम्। साम्प्रतं वार्ताः विस्तृतीकृताः। वन्दे मातरम् इत्येतस्य राष्ट्रगीतस्य 50-अधिकैकशतवर्षपूर्तिक्रमम् आधृत्य लोकसभायाम् अद्य ऐतिहासिकी चर्चा भवेत्। प्रधानमन्त्री नरेन्द्र मोदी अद्य मध्याह्ने नाम 12:00 चर्चायाः एतस्याः समारम्भं कुर्यात्। तावत् अनुमीयते यत् 10 होराः यावत् विशेषसत्रस्य एतस्य अनुष्ठानं भवेत् इति। DGCA इत्येतस्य कारणख्यापनसन्देशस्य प्रत्युत्तरार्थम् अद्य सायं 6:00 यावत् समयः तावत् विनिर्धारितः अस्ति। केन्द्रप्रशासनस्य अधिकसाकाङ्क्षकार्यान्वयनदृष्टेः पश्चात् विमानसेवासञ्चालने सततं परिष्करणमपि दृश्यमानमस्ति। अपरत्र पूर्वरेलमन्त्रिणं लालू प्रसादं समेत्य तदीयपरिवारजनान् आलक्ष्य अद्य विशिष्टः निर्णयः स्यात्। भूमिप्रदानापेक्षया वृत्तिसमर्पणपरे प्रकरणे दिल्ल्याः राउज़ एवेन्यू कोर्ट इत्याख्ये न्यायालये अद्य विशेषवादश्रवणं भवेत्। पश्चिमबङ्गालराज्ये सततं वर्धमानानां विवादतुष्टीकरणारोपाणां क्रमे कोलकातानगर्याः ऐतिहासिके ब्रिगेड् परेड् इत्याख्ये प्राङ्गणे लक्षाधिकसनातनधर्मिभिः सामूहिकः गीतापाठः विहितः। भाजपा इत्येतस्य दलस्य आरोपः अस्ति यत् ममतायाः तुष्टीकरणप्रधानराजनीतिः पश्चिमबङ्गालराज्यं तत्र आनीतवती यत्र हुमायूं कबीरसदृशाः TMC इत्येतद्दलविधायकाः बाबर इति नाम्ना मस्जिद् इत्येतस्य निर्माणं विधातुं साक्षात् आग्रहं कुर्वन्ति। भाजपा इत्येतेन दलेन अधिममता प्रशासनम् आरोपितं यत् तस्याः शासनस्य एव परिणामः एषः यत् अनेकवर्षेभ्यः बहुसङ्ख्यकसमुदायस्य आस्था सततं न्यक्कृता अस्ति इति। एतस्मिन् राजनीतिपरिक्रमे स्वामी रामदेव धीरेन्द्रशास्त्री इत्येतान् समेत्य अनेकसत्पुरुषाः तत्र गीतापाठे स्थिताः दृष्टिं गताः। धार्मिकसांस्कृतिकदृग्भ्याम् एकत्वस्य सन्देशं च ते उपदिष्टवन्तः। तावत् गीतापाठे आगतेन विशालजनसमुदायेन ममता प्रशासनाय स्पष्टः सन्देशः एषः दत्तः यत् राज्ये सनातनपरम्परापीडनस्य कस्यचिदपि प्रयासस्य प्रत्युत्तरम् इदानीं जनता स्वयं दास्यति इति। अवधेयमस्ति यत् अधिभारतं गीतामहोत्सवः सश्रद्धम् आयोजितमेव गतः। एतदेव अवसरे गुजरातराज्यस्य 34 जनपदेषु प्रथमवारं युगपद्गीतामहोत्सवः आयोजितः। एतदवसरे मुख्यमन्त्रिणा भूपेन्द्रभाई पटेल इत्येतेन लोकार्पितायाः श्रीमद्भगवद्गीतायोजनायाः अन्तर्गतं शिक्षामन्त्रिणः डॉक्टर प्रद्युम्न वाजा इत्येतस्य मार्गदर्शने गुजरातराज्यसंस्कृतपरिषदः अध्यक्षस्य हिमाञ्जय पालिवाल इत्येतस्य नेतृत्वे अथ राज्यस्य समस्तेषु जनपदेषु जनपदशिक्षणाधिकारिणाम् अध्यक्षतायां च ज्ञानस्य आध्यात्मिकतायाः संस्कृतेश्च उत्सवस्य गीतामहोत्सवस्य भव्यम् आयोजनम् अचिरमेव अभवत्।
तेलङ्गानाराज्यस्य राजधान्यां हैदराबादनगरे डिसेम्बर् मासस्य 8 दिनाङ्कात् नाम अद्य प्रभृति अष्टमः द्विदिवसीयं तेलङ्गाना राइजिंग ग्लोबल समिट इत्येतत् वैश्विकशिखरसम्मेलनम् आरभते, यत्र शीर्षस्तरीयाः वैश्विकनेतारः, उद्योगप्रमुखाः, विशेषज्ञाः च प्रतिभागितां करिष्यन्ति। एते सर्वे ऊर्जा, प्रविधि, स्वास्थ्यसेवा, नवोद्यमादिषु क्षेत्रेषु भाविषु 27 सत्रेषु प्रतिभागितां करिष्यन्ति। विश्व स्वास्थ्य संघटनं, वर्ल्ड बैंक, एशियन डेवलपमेंट बैंक, यूनिसेफ इत्यादीनि प्रमुखानि अन्ताराष्ट्रियसंघटनानि अपि एतस्मिन् कार्यक्रमे सम्मिलितानि भविष्यन्ति। एतदवसरे राज्यं तेलङ्गाना राइजिंग 2047 विजन डॉक्युमेंट इत्येतदपि प्रवर्तयिष्यति। पीवी सिन्धु, अनिल कुम्बले इत्येवं विधाः प्रथिताः जनाः अपि एतस्मै सम्मेलनाय आमन्त्रिताः सन्ति। साम्प्रतं वार्ता काशी तमिल संगमम् इत्येतेन सम्बद्धा। भाषा न केवलं व्यवहारसाधिका अपितु हृदयसंयोजनस्य सुष्ठु माध्यमरूपा अपि भवति। एतस्यैव विशेषतया निदर्शनं काशी तमिल संगमम् इत्येतस्य 4थे संस्करणे जायमानमस्ति। वस्तुतः काशी तमिल संगमम् इत्यत्र सहभागितायै तमिलनाडुराज्यतः समागताः 50 संख्याकाः हिन्दीभाषाविदः शिक्षकाः अधुना काशीनगर्याः सेंट्रल हिंदू बॉयज स्कूल इत्याख्ये विद्यालये तमिलभाषां पाठयन्तः सन्ति। एतेन पदक्षेपेण विद्यार्थिनः नूनं विशेषेण नवेन च उत्साहेन सम्पन्नाः अवलोकितं गताः। ग्रन्थप्रकाशनोत्सवनाम्ना केन्द्रीय संस्कृत विश्वविद्यालयेन सद्यैव विशिष्टं समायोजनं विहितं, यत्र 43 संख्याकानां विशिष्टानां संस्कृतग्रन्थानां युगपद्विमोचनं जातम् इति विदितवार्ताः भवन्तः जानन्ति एव। तावत् संस्कृतग्रन्थानां समेषां प्रविधिसहकृतम् अध्यन्तरजालमपि यथायुगम् उपस्थापनं स्यादिति ध्यात्वा केन्द्रीय संस्कृत विश्वविद्यालयेन विशिष्टः प्रयत्नः विधीयमानः अस्ति। केवलं पुस्तकरूपेण वयं मुद्रयामः, कमपि ग्रन्थं प्रकाशयामः चेत् तत् चिरकालं न तिष्ठति। तस्य पुस्तकस्य अथवा ग्रन्थस्य वयोमितिः भवति। परन्तु तदेव वैश्विकी भाषा इति यदुच्यते अद्यत्वे यूनिकोड मध्ये यदि वयं संगृह्य तद् ओपन एक्सेस रूपेण मुक्ताभिगमरूपेण सम्पादयामः, ओपन एक्सेस इति उच्यते। तेन एकस्मिन्नेव समये विश्वस्य यस्मिन् कस्मिन्नपि कोणे उपविष्टः जनः तद् पठितुं शक्नोति। अतः इदानीं क्रमशः विविधानां ग्रन्थानाम् एवमेव शोधपत्रिकायाः अपि ई बुक् रूपेण एवमेव ओपन एक्सेस जर्नल रूपेण मुक्ताभिगम शोधपत्रिका रूपेण अपि अस्माभिः कार्यम् आरब्धमस्ति। केन्द्रीय संस्कृत विश्वविद्यालयेन प्रकाश्यमानां संस्कृत विमर्शः इत्याख्यां शोधपत्रिकाम् अध्यन्तर्जालं पठितुं न केवलं देशतः प्रत्युत विदेशेभ्यः अपि सहस्रशः पाठकाः लभ्यमानाः इति नूनं संस्कृतप्रियेभ्यः हर्षास्पदम्। केवलं 10 दिवसेषु विभिन्नराष्ट्राणां 10,000 तत्र पाठकाः एनां पत्रिकां संस्कृतपत्रिकां पठितवन्तः। वयम् आधुनिकप्रविधिम् उपयुज्य कः जनः, कः पाठकः, कियन्तं कालं तत्र पठितवान्, तस्य कस्मिन् लेखे अभिरुचिः, एतत् सर्वमपि ज्ञातुं शक्यते। अतः प्रविधेः उपयोगेन वयम् अस्माकं पाठकानां प्रतिक्रियाम्, अस्माकं पाठकैः उपयुक्तस्य समयस्यापि परिज्ञानं प्राप्तुं शक्नुमः। अनेन अस्माकं कर्मणि प्रतिपुष्टिः अपि लभ्यते इत्यतः अधिकाधिकं केवलं प्रिंटिंग रूपेण एव न, अपि तु प्राविधिकरूपेण अपि संस्कृतज्ञैः एतेषां ग्रन्थानाम् उपारोपणमपि अन्तर्जालेषु कर्तव्यम् इति अहम् अभिप्रेमि। नवदिल्लीस्थेन भारतीय विद्याभवनेन अनतिचिरमेव प्रसिद्धस्य विशिष्टस्य च योगवासिष्ठ ग्रन्थस्य रशियन भाषायां जातस्य अनुवादस्य लोकार्पणं विहितम्।
एतमनुवादं भारतीयविद्याभवनस्य डॉक्टर शशिबाला इत्यसौ रशियादेशस्य वोल्गा व्लासेंको इत्यसौ च विहितवत्यौ इति अवधेयास्पदं तथ्यम्। पाकिस्तानदेशे सक्रियाणि लश्करे तैयबा जैश ए मोहम्मद इत्येतानि आतङ्किसङ्घटनानि समेत्य तदीयानि समर्थकानि च सङ्घटनान्तराणि विरुध्य इतोपि कठोर प्रतिबन्धाचरणार्थं भारत-संयुक्तराज्य अमेरिकादेशाभ्यां युगपत्समाह्वानं विहितमस्ति। नवदिल्ल्याम् आयोजिते आतङ्कप्रत्युत्तराधृते 21तमे संयुक्ते समुपवेशने उभाभ्यां देशाभ्याम् आतङ्कवादस्य सर्वाणि अपि स्वरूपाणि भृशं विनिन्दितानि। समुपवेशने अत्र देशद्वयस्य अधिकारिभिः प्रविधेः कुत्सितप्रयोगस्य विषये, आतङ्कवादप्रसारार्थं दीयमानधनसाहाय्यस्य विषये अथ आतङ्कप्रसाराय कृत्रिमबुद्धिमत्तायाः आह्वानादिविषये अपि व्यापकं समीक्षणं विहितम्। ब्रिस्बेन् इत्यस्य अगावा इत्याख्ये क्रीडाङ्गणे जाता एशेज इत्येतस्याः प्रसिद्धायाः श्रृङ्खलायाः द्वितीया निकषस्पर्धा ऑस्ट्रेलिया दलेन 8 स्तोभैः विजिता। एवं पर्थ इत्यतः पश्चात् ब्रिस्बेन् इत्यत्रापि इंग्लैंड दलेन ऑस्ट्रेलिया दलविरुद्धं पराजयः एव अधिगतः। तावत् इंग्लैंड दलस्य नायकः बेन् स्टोक्स इत्यसौ द्वितीयनिकषस्पर्धायां पणकं विजित्य आदौ धावनाङ्कसमर्जनपरं निर्णयं गृहीतवान्। प्रथमे पर्याये इंग्लैंड दलेन 34,300 धावनाङ्कानामेव समर्जनं विहितं। यदि प्रत्युत्तरे ऑस्ट्रेलिया दलेन 11,500 धावनाङ्कान् समर्ज्य इंग्लैंड दलापेक्षया 77,100 धावनाङ्कानाम् अग्रत्वम् अधिगतम्। द्वितीये पर्याये इंग्लैंड दलं पुनः 1,44,200 धावनाङ्कान् एव आसादितवत्। अस्यां स्थित्याम् ऑस्ट्रेलिया दलाय 65 धावनाङ्कपरं विजयलक्ष्यमाप्तं, यच्च एतेन दलेन सहजतया अधिगतम्। एतस्यां स्पर्धायां श्रेष्ठक्रीडकस्य सम्माननम् ऑस्ट्रेलिया दलस्य मिचेल् स्टार्क इत्यसौ लब्धवान्, येन एतस्यां निकषस्पर्धायां 8 स्तोभग्रहणपुरस्सरं 77 धावनाङ्काः अपि समर्जिताः। ISSF वर्ल्ड कप इत्याख्य प्रतियोगितायां भारतस्य सम्यक् प्रदर्शनं जायमानमस्ति। सिमरनप्रीत इत्येतया स्वर्णपदकं विजितम्। अथ ऐश्वर्य तोमर अनीश भानवाला इत्येतेन युगलेन अपि एतस्यामेव प्रसिद्धायां प्रतियोगितायां रजतपदकम् अधिगतम्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।